तस्य सुम्नमसीमहि तस्य सुम्नमसीमहि तस्य सुम्नमसीमहि तस्य भक्षमसीमहि तस्य भक्षमसीमहि तस्य भक्षमसीमहि वाद्युषाणा सोमस्य तृप्यत वाद्युषाणा सोमस्य तृप्यत वाद्युषाणा सोमस्य तृप्यत मित्रो जनान् प्रसमित्रा मित्रो जनान् प्रसमित्रा मित्रो जनान् प्रसमित्रा यस्मान्न जातः परो अन्यो अस्ति यस्मान्न जातः परो अन्यो अस्ति यस्मान्न जातः परो अन्यो अस्ति यदा विवेश भुवनानि विश्वा यदा विवेश भुवनानि विश्वा यदा विवेश भुवनानि विश्वा प्रजापति प्रजया संविधानः प्रजापति प्रजया संविधानः प्रजापति प्रजया संविधानः त्रीणि ज्योतिगुंसि स च देश षोडशी त्रीणि ज्योतिगुंसि स च देश षोडशी त्रीणि ज्योतिगुंसि स च देश षोडशी एष ब्रह्माय ऋत्वियः एष ब्रह्माय ऋत्वियः एष ब्रह्माय ऋत्वियः इन्द्रो नाम श्रुतोघणे इन्द्रो नाम श्रुतोघणे इन्द्रो नाम श्रुतोघणे तस्य सुम्नमसीमहि तस्य भक्षमसीमहि वाद्युषाणा सोमस्य तृप्यत मित्रो जनान् प्रसमित्रा यस्मान्न जातः परो अन्यो अस्ति यदा विवेश भुवनानि विश्वा प्रजापति प्रजया संविधानः त्रीणि ज्योतिगुंसि स च देश षोडशी एष ब्रह्माय ऋत्वियः इन्द्रो नाम श्रुतोघणे